सप्तत्रिंशः सर्गः। हनुमता विश्वरूपदर्शनम्। सीता सा वचनं श्रुत्वा पूर्णचन्द्रनिभानना हनुमन्तमुवाचेदं धर्मार्थसहितं वचः अमृतं विषसंसृष्टं त्वया वानरभाषितं यच्च नान्यमनारामो यच्च शोकपरायणः ऐश्वर्ये वासु विस्तीर्णे व्यसने वासु दारुणे रज्ज्वेव पुरुषं बद्ध्वा कृतान्तः परिकर्षति विधिर्नूनमसंहार्य प्राणिनां प्लवगोत्तम सौमित्रिं मां च रामं च व्यसने पश्य मोहितान् शोकस्यास्य कदापारं राघवो अधिगमिष्यति प्लवमानः परिश्रान्तो हतनौः सागरे यथा राक्षसानां क्षयं कृत्वा सूदयित्वा च रावणं लङ्काम् उन्मूलितां कृत्वा कदा द्रक्ष्यति मां पतिः स वाच्य सन्त्वरस्वेति यावदेव न भूर्यते अयं संवत्सरः कालस्तावद्धि मम जीवितम् वर्तते दशमो मासो द्वौ तु शेषः प्लवङ्गम रावणेन नृशंसेन समयो यः कृतो मम विभीषणेन च भ्रात्रा मम निर्यातनं प्रति अनुनीतप्रयत्नेन न च तत्कुरुते मतिं मम प्रतिप्रदानं हि रावणस्य न रोचते रावणं मार्गते सङ्ख्ये मृत्युकालवशं गतं ज्येष्ठा कन्या नला नाम विभीषणसुता कफे तया ममेदमाख्यातं मात्रा प्रहितया स्वयं आशंसेयं हरिश्रेष्ठ क्षिप्रं मां प्राप्स्यते पतिः अन्तरात्मा हि मे शुद्धस्तस्मिंश्च बहवो गुणाः उत्साह पौरुषं सत्त्वं मानृशंस्यं कृतज्ञता विक्रमश्च प्रभावश्च सन्तीवान् नरराघवे चतुर्दशसहस्राणि राक्षसानां जघानयः जनस्थाने विना भ्रात्रा शत्रुः कस्तस्य नोद्विजेत् न स शक्यस्तुलयितुं व्यसनैः पुरुषर्षभः अहं तस्य प्रभावज्ञा शक्रस्येव पुलोमजा शरजालांशुमान् शूर कपेरामदिवाकरः शत्रुरक्षोमयं तोयम् उपशोषं नयिष्यति इति सञ्जल्पमानां तां रामाते शोककर्षिताम् अश्रुतं पूर्णनयना उवाच वचनं कपिः श्रुत्वैव तु वचो मह्यं क्षिप्रं नेष्यति राघवः चमूं प्रकर्षन् महतीं हर्युक्ष गणसङ्कुलाम् अथवा मोचयिष्यामि त्वामद्यैव हि रावणात् अस्मादुःखादुपारोह मम पृष्ठमनिन्दिते त्वां तु पृष्ठगतां कृत्वा संतरिष्यामि सागरम् शक्तिरस्ति हि मे वोढुं लङ्कामपि स रावणाम् अहं प्रस्रवणस्थाय राघवायाद्य मैथिली प्रापयिष्यामि शक्राय हव्यं हुतमिवानलः द्रक्ष्यस्यद्येव वैदेही राघवं सह लक्ष्मणं व्यवसाय समायुक्तं विष्णुं दैत्यवधे यथा त्वद्दर्शनकृतोत्साहम् आश्रमस्थं महाबलं पुरन्दरमिवासीनं नाकराजस्य मूर्धनि पृष्ठमारोह मे देवी मा विकाङ्क्षस्व शोभने योगमन् विच्छ रामेण शशाङ्केनेव रोहिणि कथयन्तीव चन्द्रेण सङ्गमिष्यसि रोहिणि न त्वष्टमधिरोह त्वं तराकाशे महार्णवम् न हि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गने अनुगन्तुं गतिं शक्ताः सर्वे लङ्कानिवासिनः यथैवाहमिह प्राप्तस्तथैवाहम् असंशयं यास्यामि पश्य वैदेही त्वामुद्यम्य विहायसं मैथिली तु हरिश्रेष्ठा श्रुत्वा वचनमुत्तमं हर्षविस्मित सर्वाङ्गी हनुमन्तम् अथाब्रवीत् हनुमन् दूरमध्वानं कथं मां वोढुमिच्छसि तदेव खलु ते मन्ये कवित्वं हरियूथव कथं वाल्पशरीरस्त्वं मामितो नेतुमिच्छसि प्रकाशं मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभ सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान् नवं परिभवं कृतं न मे जानाति सत्त्वं वा प्रभावं वा सीतेक्षणा तस्मात् पश्यतु वैदेही यद्रूपं मम कामतः इति संचिन्त्य हनुमान् तदा प्लवगसत्तमः दर्शयामास वैदेह्या
स्वं रूपम् अहिमर्दनः स तस्मात् पादपात् धीमानाप्लुत्य प्लवगर्षभः ततो वर्धितुमारेभे सीताप्रत्ययकारणात् मेरुमन्दरसङ्काशो बभौ दीप्तानलप्रभः अग्रते व्यवदस्ते च सीताया वानरोत्तमः हरिपर्वतसङ्काशस्ताम्रवक्त्रो महाबलः वज्रदंश्रनखो भीमो वैदेहीमिदमब्रवीत् प्रपर्वतवनोद्देशां साष्टप्राकारतोरणं लङ्कामिमां सनाथां वा नयितुं शक्तिरस्ति मे तदवस्थाप्यतां बुद्धिरलं देवी विकाङ्क्षया विशोकं कुरु वैदेही राघवं स लक्ष्मणं तं दृष्ट्वा चलसङ्काशम् उवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतस्यौरथं सुतं तव सत्त्वं बलं चैव विजानामि महाकवे वायोरिव गतिं चापि तेजश्चाग्नेरिवाद्भुतं प्राकृतोऽन्यः कथं चेमां भूमिमागन्तुमर्हति उदधेरप्रमेयस्य पारं वा नरपुङ्गव जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रधार्याशु कार्यसिद्धिर्महात्मनः अयुक्तं तु कपिश्रेष्ठ मया गन्तुं त्वया सह वायुवेगतवेगस्य वेगो मां मोहयेत्तव अहमाकाशमापन्ना ह्युपर्युपरे सागरं प्रपतेयं हि ते पृष्ठाद् भयाद्वेगेन गच्छतः पतिता सागरे चाहं तिमिनक्रज्जशाकुले भवेयमाशु विवशा यादसामन्नमुत्तमं न च शक्ष्ये त्वया सार्धं गन्तुं शत्रुविनाशन कलत्रवति सन्देहस्त्वय्यपि स्याद संशयः क्रियमाणां तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुरादिष्ट रावणेन दुरात्मना तैस्त्वं परिवृतः शूरैः शूलमुद्गरपाणिभिः भवेस्त्वं संशयं प्राप्तो मया वीरकलत्रवान् सायुधा बहवो व्योम्नि राक्षसास्त्वं निरायुधः कथं शक्ष्यसि संयोद्धुं मां चैव परिरक्षितुं युध्यमानस्य रक्षोभिस्तव तैः क्रूरकर्मभिः प्रपतेयं हि ते पृष्ठाद् भयाता कपिसत्तम अथ रक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्पराये त्वां जयेयुः कपिसत्तम अथवा युध्यमानस्य ततेयं विमुखस्य ते पतितां च गृहीत्वा मां नयेयुः पापराक्षसाः मां वा हरेयुस्त्वदस्ताद् विशसेयुरथापि वा अव्यवस्थौ हि दृश्येते युद्धे जय पराजयौ अहं वापि विपद्येयं रक्षोभिरभिसर्जिता तत्प्रयत्नो हरिश्रेष्ठ भवे निष्फल एव तु कामं त्वम् अतिपर्याप्तो निहन्तुं सर्वराक्षसान् राघवस्य यशो हि यत् त्वया शस्त्रैस्तु राक्षसैः अथवादाय रक्षांसि न्यसेयुः संहृते हि मां यत्र ते नाभिजानीयुर्हरयो नास्ति राघव प्रयत्नस्तु मदर्थोऽयं तदस्तव निरस्तकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायात्तं राघवस्य महात्मनः भ्रातॄणां च महाबाहो तव राजकुलस्य च तौ निराशौ मदर्थं तु शोकसन्तापकर्षितौ सः सर्वर्क्षहरिभिस्त्यक्षतः प्राणसङ्ग्रहं भर्तृभक्तिं पुरस्कृत्य रामादन्यस्य वानर नाहं प्रष्टुं स्वतो गात्रमिच्छेयं वानरोत्तम यदहं गात्रसंस्पर्शं रावणस्य बलाद्गता अनीशा किं करिष्यामि विनाथा विवशा सती यदि रामो दशग्रीवम् इह हत्वा स बान्धवं मामितो गृह्य गच्छेत तत्तस्य सदृशं भवेत् श्रुता हि दृष्टश्च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्ग राक्षसा भवन्ति रामेण समाहि संयुगे समीक्षतं संयति चित्रकार्मुकं महाबलं वासवतुल्यविक्रमं स लक्ष्मणं को विषहेत राघवं हुताशनं दीप्तमिवानिलेरितं स लक्ष्मणं राघवमाजिमर्दनं दिशागजं
तमिव व्यवस्थितं सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमं शरार्चिषं स मे हरिश्रेष्ठ सलक्ष्मणं पतिं सयूतपं क्षिप्रमिहोपपादय शिराय रामं प्रतिशोककर्षितां कुरुष्व मां वानरमुख्य हर्षिताम्। इति श्रीमद् रामायणे सुन्दरकाण्डे 37 सर्गः।